దారుణ పూజ అయిన తర్వాత పూజ చేస్తారు పూజ చేసిన పూజ हरि ओम विष्णुर्विष्णुर्विष्णु श्रीमतां भगवताज्ञया भगवता प्रीत्यर्थम भगवताज्ञया कैंगिर्य रूपम संकल्पिता श्री लक्ष्मी समेत श्री नृसिंहस्वामिनः कल्याण महोत्सवांगेन त्वा पारयाधीरामृतेन महोत्सवांगे व्रतमोधिवसे अध्यापनं प्रातः काले अस्यानाम् आराधनं च कर्तुं च करिष्येत् विष्णुर्विष्णुर्विष्णुः ओम चिदंदे पुंडरीकाक्ष नमस्ते विश्वभावना नमस्ते अस्तु ऋषिकेश महापुरुषाय पूर्वजाः सगदां श्रीलक्ष्मीनारायणाय नमः अथ दैवाज्ञया पूर्वगतिज्ञेन स्वदैवता प्रार्थनां च करिष्येत् हरिः ओम श्रीशैलेशदया पात्रं धीभक्त्यार्घवगुणार्घवो यदेन्द्रप्रवरं वन्दे रम्यजा मातरं मुनियो लक्ष्मीनाथसमारम्भां नादयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् यो नित्यमच्युतपदां मृगमरुग्मरुग्मः व्यावोदस्थलितराणि तृणाय मेने अस्माद्गुरोर्भगवतैकदैवेकसिन्धो रामानुजश्च चरणं चरणं प्रपद्ये मातापिता यवदयस्थन विभूतिः सर्वं यदेव नियमेन सर्वं हदेन्मयानाम् यद्यस्य न कुलपतेर्वकुलाभिरामम् श्रीमदाङ्ग्रयुगरं प्रणमामि मूर्ध्नाः भूतं सरच्छमवदास्त्वाय भट्टनाथ श्रीभक्तिसार कुलशेखर योगिवाहान् भक्ताङ्ग्रिणेनुपरकाल यतीन्द्रमिश्रान् श्रीपदाङ्कराङ्कुरमुनिं प्रणतोऽस्मि नित्यं అందరూ చేతుల అక్షతలు పట్టుకొని మీ ఇష్ట దైవాన్ని ఒకసారి లక్ష్మీనరసింహస్వామిని స్మరించుకొని నమస్కారం చేసుకోండి. ओम श्रीमदां भगवदाज्ञया अध्यावरं गुरु श्री लक्ष्मीनरसिंहस्वामी कल्याण महोत्सवांगने तवैताप्रदं प्रार्थनां च करिष्येत्. ओम श्रीमन् भगवन्नारायणाभिमतानुरूप रूपस्वरूप गुण विभवैश्वर्यशीलाध्यनमधिकानि संज्ञा कल्याण गुणगणा पद्मवनालयान् भगवते श्रियं देवी नित्यानपायिनी निरवध्यां देवदेव दिव्यमहिषीम् अखिल जगन्मातरम् अस्मद्मातरम् अशरण्यशरण्याम् अनन्यशरणः शरणमहं प्रपद्येत. ओम यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिर्ध्रुवानि तिर्मतिर्मम सुते सकल कल्याणं भाजते यत्र जायते. ओम तदेव लग्नं सुदिनं तदेव ताराफलं चन्द्रफलं तदेव विद्याफलं दैवफलं तदेव लक्ष्मीपदे तेऽङ्गिरियुगं स्मरामि.